श्रीगोपालसहस्रनामस्तोत्रम्। ॐ कीलं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालको महीपालः सर्ववन्द्रान्तपरगः कृशः कमलपत्राक्षः पुण्डरीकः सनातनः गोपतिभूप्रतिः शास्त्रा प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्दसुः मत्स्यो भीमः कुहुभर्ता हर्ता वराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरीपीर्यकारकः कमलामुखलोलाक्षः पुण्डरीकः सुभावः ध्रुवासः कपिलो भूमोः सिन्धुसागरसङ्गमः गोविन्दो गोपतिगोत्रोः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिको कुलतात्रा दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोधारी कामिकामकलानिधिः कलङ्करहितचन्द्रो बिम्बाशो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुधर्ममर्दनः सहस्राक्षपुरीभेता महामारी विनाशनः शिवः शिवतमो भेता बालारातिप्रपूजकः कुमारी वरदायी च वैरण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीपति श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवतीर्मणो रामांश चलचारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियः पतिः सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः राधा राधायितो राधी राधाचित्तप्रमोदकः राधारतिसुखोपेतो राधामोहन्ततत्परः राधावशीकरो राधा हृदयाम्भोजषट्पदः। ॐ कीलं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालको महीपालः सर्ववन्द्रान्तपरगः कृशः कमलपत्राक्षः पुण्डरीकः सनातनः गोपतिभूप्रतिः शास्त्रा प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्दसुः मत्स्यो भीमः कुहुभर्ता हर्ता वराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरीपीर्यकारकः कमलामुखलोलाक्षः पुण्डरीकः सुभावः ध्रुवासः कपिलो भूमोः सिन्धुसागरसङ्गमः गोविन्दो गोपतिगोत्रोः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिको कुलतात्रा दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोधारी कामिकामकलानिधिः कलङ्करहितचन्द्रो बिम्बाशो बिम्बसत्तमः मालाकारः कृपाकारः। कोकिलास्वरभूषणः। रामो नीलाम्बरो देवो हलिदुदर्ममर्दनः। सहस्राक्षपुरीभेता महामारी विनाशनः। शिवः शिवतमो भेता बालारातिप्रपूजकः। कुमारी वरदायी च वेरण्यो मीनकेतनः। नरो नारायणो धीरो राधापतिरुदारधिः। श्रीपति श्रीनिधिः श्रीमान् मापतिः प्रतिराजः। वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः। रेवतीर्मणो रामांश चलशारुलोचनः। रामायण शरीरोऽयं रामी रामः श्रियः पतिः। सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः। राधा राधायितो राधी राधाचित्तप्रमोदकः। राधारतिसुखोपेतो राधामोहन्ततत्परः। राधावशीकरो राधा हृदयाम्भोजषट्पदः। ॐ कीलं देवः कामदेवः कामबीजशिरोमणिः। श्रीगोपालको महीपालः सर्ववन्द्रान्तपरगः। कृशः कमलपत्राक्षः पुण्डरीकः सनातनः। गोपतिभूप्रतिः शास्त्रा प्रहर्ता विश्वतोमुखः। आदिकर्ता महाकर्ता महाकालः प्रतापवान्। जगज्जीवो जगद्धाता जगद्भर्ता जगद्दसुः। मत्स्यो भीमः कुहुभर्ता हर्ता वराहमूर्तिमान्। नारायणो हृषीकेशो गोविन्दो गरुडध्वजः। गोकुलेन्द्रो महाचन्द्रः सर्वरीपीर्यकारकः। कमलामुखलोलाक्षः पुण्डरीकः सुभावः। ध्रुवासः कपिलो भूमोः सिन्धुसागरसङ्गमः। गोविन्दो गोपतिगोत्रोः कालिन्दीप्रेमपूरकः। गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः। नन्दादिको कुलतात्रा दाता दारिद्र्यभञ्जनः। सर्वमङ्गलदाता च सर्वकामप्रदायकः। आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः। गजगामी गजोधारी कामिकामकलानिधिः। कलङ्करहितचन्द्रो बिम्बाशो बिम्बसत्तमः। मालाकारः कृपाकारः कोकिलास्वरभूषणः। रामो नीलाम्बरो देवो हलिदुदर्ममर्दनः। सहस्राक्षपुरीभेता महामारी विनाशनः। शिवः शिवतमो भेता बालारातिप्रपूजकः। कुमारी वरदायी च वेरण्यो मीनकेतनः। नरो नारायणो धीरो राधापतिरुदारधिः। श्रीपति श्रीनिधिः श्रीमान् मापतिः प्रतिराजः। वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः। रेवतीर्मणो रामांश चलशारुलोचनः। रामायण शरीरोऽयं रामी रामः श्रियः पतिः। सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः। राधा राधायितो राधी राधाचित्तप्रमोदकः। राधारतिसुखोपेतो राधामोहन्ततत्परः। राधावशीकरो राधा हृदयाम्भोजषट्पदः। ॐ कीलं देवः कामदेवः कामबीजशिरोमणिः। श्रीगोपालको महीपालः सर्ववन्द्रान्तपरगः। कृशः कमलपत्राक्षः पुण्डरीकः सनातनः। गोपतिभूप्रतिः शास्त्रा प्रहर्ता विश्वतोमुखः। आदिकर्ता महाकर्ता महाकालः प्रतापवान्। जगज्जीवो जगद्धाता जगद्भर्ता जगद्दसुः। मत्स्यो भीमः कुहुभर्ता। हर्ता वराहमूर्तिमान्। नारायणो हृषीकेशो गोविन्दो गरुडध्वजः। गोकुलेन्द्रो महाचन्द्रः सर्वरीपीर्यकारकः। कमलामुखलोलाक्षः पुण्डरीकः सुभावः। ध्रुवासः कपिलो भूमोः सिन्धुसागरसङ्गमः। गोविन्दो गोपतिगोत्रोः कालिन्दी प्रेमपूरकः। गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः। नन्दादिको कुलतात्रा दाता दारिद्र्यभञ्जनः। सर्वमङ्गलदाता च सर्वकामप्रदायकः। आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः। गजगामी गजोधारी कामिकामकलानिधिः। कलङ्करहितचन्द्रो बिम्बाशो बिम्बसत्तमः। मालाकारः कृपाकारः कोकिलास्वरभूषणः। रामो नीलाम्बरो देवो हलिदुधर्ममर्दनः। सहस्राक्षपुरीभेता महामारी विनाशनः। शिवः शिवतमो भेता बालारातिप्रपूजकः। कुमारी वरदायी च वैरण्यो मीनकेतनः। नरो नारायणो धीरो राधापतिरुदारधिः। श्रीपति श्रीनिधिः श्रीमान् मापतिः प्रतिराजः। वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः। रेवतीर्मणो रामांश चलचारुलोचनः। रामायण शरीरोऽयं रामी रामः श्रियः पतिः। सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः। राधा राधायितो राधी राधाचित्तप्रमोदकः। राधारतिसुखोपेतो राधामोहन्ततत्परः। राधावशीकरो राधा हृदयाम्भोजषट्पदः। ॐ कीलं देवः कामदेवः कामबीजशिरोमणिः। श्रीगोपालको महीपालः सर्ववन्द्रान्तपरगः। कृशः कमलपत्राक्षः पुण्डरीकः सनातनः। गोपतिभूप्रतिः शास्त्रा प्रहर्ता विश्वतोमुखः। आदिकर्ता महाकर्ता महाकालः प्रतापवान्। जगज्जीवो जगद्धाता जगद्भर्ता जगद्दसुः। मत्स्यो भीमः कुहुभर्ता हर्ता वराहमूर्तिमान्। नारायणो हृषीकेशो गोविन्दो गरुडध्वजः। गोकुलेन्द्रो महाचन्द्रः सर्वरीपीर्यकारकः। कमलामुखलोलाक्षः पुण्डरीकः सुभावः। ध्रुवासः कपिलो भूमोः सिन्धुसागरसङ्गमः। गोविन्दो गोपतिगोत्रोः कालिन्दी प्रेमपूरकः। गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः। नन्दादिको कुलतात्रा दाता दारिद्र्यभञ्जनः। सर्वमङ्गलदाता च सर्वकामप्रदायकः। आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः। गजगामी गजोधारी कामिकामकलानिधिः। कलङ्करहितचन्द्रो बिम्बाशो बिम्बसत्तमः। मालाकारः कृपाकारः कोकिलास्वरभूषणः। रामो नीलाम्बरो देवो हलिदुधर्ममर्दनः। सहस्राक्षपुरीभेता महामारी विनाशनः। शिवः शिवतमो भेता बालारातिप्रपूजकः। कुमारी वरदायी च वैरण्यो मीनकेतनः। नरो नारायणो धीरो राधापतिरुदारधिः। श्रीपति श्रीनिधिः श्रीमान् मापतिः प्रतिराजः। वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः। रेवतीर्मणो रामांश चलचारुलोचनः। रामायण शरीरोऽयं रामी रामः श्रियः पतिः। सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः। राधा राधायितो राधे राधाचित्तप्रमोदकः। राधारतिसुखोपेतो राधामोहन्ततत्परः। राधावशीकरो राधा हृदयाम्भोजषट्पदः। ॐ कीलं देवः कामदेवः कामबीजशिरोमणिः। श्रीगोपालको महीपालः सर्ववन्द्रान्तपरगः। कृशः कमलपत्राक्षः पुण्डरीकः सनातनः। गोपतिभूप्रतिः शास्त्रा प्रहर्ता विश्वतोमुखः। आदिकर्ता महाकर्ता महाकालः प्रतापवान्। जगज्जीवो जगद्धाता जगद्भर्ता जगद्दसुः। मत्स्यो भीमः कुहुभर्ता हर्ता वराहमूर्तिमान्। नारायणो हृषीकेशो गोविन्दो गरुडध्वजः। गोकुलेन्द्रो महाचन्द्रः सर्वरीपीर्यकारकः। कमलामुखलोलाक्षः पुण्डरीकः सुभावः। ध्रुवासः कपिलो भूमोः सिन्धुसागरसङ्गमः। गोविन्दो गोपतिगोत्रोः कालिन्दीप्रेमपूरकः। गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः। नन्दादिको कुलतात्रा दाता दारिद्र्यभञ्जनः। सर्वमङ्गलदाता च सर्वकामप्रदायकः। आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः। गजगामी गजोधारी कामी कामकलानिधिः। कलङ्करहितचन्द्रो बिम्बाशो बिम्बसत्तमः। मालाकारः कृपाकारः कोकिलास्वरभूषणः। रामो नीलाम्बरो देवो हलिदुदर्ममर्दनः। सहस्राक्षपुरीभेता महामारी विनाशनः। शिवः शिवतमो भेता बालारातिप्रपूजकः। कुमारी वरदायी च वैरण्यो मीनकेतनः। नरो नारायणो धीरो राधापतिरुदारधिः। श्रीपति श्रीनिधिः श्रीमान् मापतिः प्रतिराजः। वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः। रेवतीर्मणो रामांश चलचारुलोचनः। रामायण शरीरोऽयं रामी रामः श्रियः पतिः। सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः। राधा राधायितो राधे राधाचित्तप्रमोदकः। राधारतिसुखोपेतो राधामोहन्ततत्परः। राधावशीकरो राधा हृदयाम्भोजषट्पदः। ॐ कीलं देवः कामदेवः कामबीजशिरोमणिः। श्रीगोपालको महीपालः सर्ववन्द्रान्तपरगः। कृशः कमलपत्राक्षः पुण्डरीकः सनातनः। गोपतिभूप्रतिः शास्त्रा प्रहर्ता विश्वतोमुखः। आदिकर्ता महाकर्ता महाकालः प्रतापवान्। जगज्जीवो जगद्धाता जगद्भर्ता जगद्दसुः। मत्स्यो भीमः कुहुभर्ता हर्ता वराहमूर्तिमान्। नारायणो हृषीकेशो गोविन्दो गरुडध्वजः। गोकुलेन्द्रो महाचन्द्रः सर्वरीपीर्यकारकः। कमलामुखलोलाक्षः पुण्डरीकः सुभावः। ध्रुवासः कपिलो भूमोः सिन्धुसागरसङ्गमः। गोविन्दो गोपतिगोत्रोः कालिन्दीप्रेमपूरकः। गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः। नन्दादिको कुलतात्रा दाता दारिद्र्यभञ्जनः। सर्वमङ्गलदाता च सर्वकामप्रदायकः। आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः। गजगामी गजोधारी कामिकामकलानिधिः। कलङ्करहितचन्द्रो बिम्बाशो बिम्बसत्तमः। मालाकारः कृपाकारः कोकिलास्वरभूषणः। रामो नीलाम्बरो देवो हलिदुदर्ममर्दनः। सहस्राक्षपुरीभेता महामारी विनाशनः। शिवः शिवतमो भेता बालारातिप्रपूजकः। कुमारी वरदायी च वैरण्यो मीनकेतनः। नरो नारायणो धीरो राधापतिरुदारधिः। श्रीपति श्रीनिधिः श्रीमान् मापतिः प्रतिराजः। वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः। रेवतीर्मणो रामांश चलचारुलोचनः। रामायण शरीरोऽयं रामी रामः श्रियः पतिः। सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः। राधा राधायितो राधी राधाचित्तप्रमोदकः। राधारतिसुखोपेतो राधामोहन्ततत्परः। राधावशीकरो राधा हृदयाम्भोजषट्पदः। श्रीगोपालसहस्रनामस्तोत्रं सम्पूर्णम्।